श्री अमावस्या संपूर्ण दोष निवारण स्तोत्रम्। श्री गणेशं नमस्कृत्य सर्वदोषविनाशकं शुभदं मङ्गलं नित्यं सर्वकार्यप्रवर्तकं कुलपापं पितृदोषं ग्रहबाधां च दारुणम् अमावास्या पठन् स्तोत्रं सर्वशान्तिं लभेन्नरः। देवी दुर्गे नमस्तुभ्यं सर्वशक्तिस्वरूपिणी दोषान् शेषान् शमय कृपया मयि वर्तय। नमः शिवाय शान्ताय सर्वदोषविनाशिने क्लेशदुःखदारिद्र्यं हरे तव स्मरणं सदा। कुलदेव्यै नमो नित्यं रक्षां कुरु मम प्रिये सर्वसङ्कटदोषघ्नीं नमामि त्वां सदा प्रिये। पितॄणां कृपया देवे जीवने स्याद्विघ्नहीनता सन्तोषं च सुखं दद्यात् दुःखदोषविनाशिनी। शान्तिः पन्था गृहस्यैव वास्तुदोषविवर्जितः मङ्गलं स्यात् सदा तत्र लक्ष्मीर्वसतु नित्यशः। ग्रहाः सदा प्रपन्नाः स्युः शान्तानो बाधकारिणः मार्गेषु न बाधा च जीवनं स्यादनायसम्। नित्यं स्तोत्रं पठेत् कश्चित् दोषमुक्तो भवेत् ध्रुवम् सर्वरोगविनाशश्च लाभो दीर्घायुषो भवेत्। अमावास्यां विशेषेण यः पठेत् श्रद्धयान्वितः सर्वदोषविनाशार्थं तस्य कार्यं सफल्यते। धर्मः पथं सदा पश्येत् कर्मसु स्फूर्तिमागतः सद्गतिर्नियता तस्य जन्म जन्मानि पूज्यते। इति स्तोत्रं महामूल्यं सर्वदोषविनाशनं श्रद्धया यः पठेत् नित्यं स भाग्यवान् भवेत् ध्रुवम्। श्रीगणेशं नमस्कृत्य सर्वदोषविनाशकं शुभदं मङ्गलं नित्यं सर्वकार्यप्रवर्तकं कुलपापं पितृदोषं ग्रहबाधां च दारुणम् अमावास्या पठन् स्तोत्रं सर्वशान्तिं लभेन्नरः। देवी दुर्गे नमस्तुभ्यं सर्वशक्तिस्वरूपिणी दोषान् शेषान् शमय कृपया मयि वर्तय। नमः शिवाय शान्ताय सर्वदोषविनाशिने क्लेशदुःखदारिद्र्यं हरे तव स्मरणं सदा। कुलदेव्यै नमो नित्यं रक्षां कुरु मम प्रिये सर्वसङ्कटदोषघ्नीं नमामि त्वां सदा प्रिये। पितॄणां कृपया देवे जीवने स्याद्विघ्नहीनता सन्तोषं च सुखं दद्यात् दुःखदोषविनाशिनी। शान्तिः पन्था गृहस्यैव वास्तुदोषविवर्जितः मङ्गलं स्यात् सदा तत्र लक्ष्मीर्वसतु नित्यशः। ग्रहाः सदा प्रपन्नाः स्युः शान्तानो बाधकारिणः मार्गेषु न बाधा च जीवनं स्यादनायसम्। नित्यं स्तोत्रं पठेत् कश्चित् दोषमुक्तो भवेत् ध्रुवम् सर्वरोगविनाशश्च लाभो दीर्घायुषो भवेत्। अमावास्यां विशेषेण यः पठेत् श्रद्धयान्वितः सर्वदोषविनाशार्थं तस्य कार्यं सफल्यते। धर्मः पथं सदा पश्येत् कर्मसु स्फूर्तिमागतः। सद्गतिर्नियता तस्य जन्म जन्मानि पूज्यते। इति स्तोत्रं महामूल्यं सर्वदोषविनाशनं। श्रद्धया यः पठेन्नित्यं स भाग्यवान् भवेत् ध्रुवम्। श्रीगणेशं नमस्कृत्य सर्वदोषविनाशकं शुभदं मङ्गलं नित्यं सर्वकार्यप्रवर्तकं। कुलपापं पितृदोषं ग्रहबाधां च दारुणम्। अमावास्या पठन् स्तोत्रं सर्वशान्तिं लभेन्नरः। देवी दुर्गे नमस्तुभ्यं सर्वशक्तिस्वरूपिणी। दोषान् शेषान् शमय कृपया मयि वर्तय। नमः शिवाय शान्ताय सर्वदोषविनाशिने। क्लेशदुःखदारिद्र्यं हरे तव स्मरणं सदा। कुलदेव्यै नमो नित्यं रक्षां कुरु मम प्रिये। सर्वसङ्कटदोषघ्नीं नमामि त्वां सदा प्रिये। पितॄणां कृपया देवे जीवने स्याद्विघ्नहीनता। सन्तोषं च सुखं दद्यात् दुःखदोषविनाशिनी। शान्तिः पन्था गृहस्यैव वास्तुदोषविवर्जितः। मङ्गलं स्यात् सदा तत्र लक्ष्मीर्वसतु नित्यशः। ग्रहा सदा प्रपन्नः स्युः शान्तानो बाधकारिणः। मार्गेषु न बाधा च जीवनं स्यादनायसम्। नित्यं स्तोत्रं पठेत् कश्चित् दोषमुक्तो भवेत् ध्रुवम्। सर्वरोगविनाशश्च लाभो दीर्घायुषो भवेत्। अमावास्यां विशेषेण यः पठेत् श्रद्धयान्वितः। सर्वदोषविनाशार्थं तस्य कार्यं सफल्यते। धर्मः पथं सदा पश्येत् कर्मसु स्फूर्तिमागतः। सद्गतिर्नियता तस्य जन्म जन्मानि पूज्यते। इति स्तोत्रं महामूल्यं सर्वदोषविनाशनं। श्रद्धया यः पठेन्नित्यं स भाग्यवान् भवेत् ध्रुवम्। श्रीगणेशं नमस्कृत्य सर्वदोषविनाशकं शुभदं मङ्गलं नित्यं सर्वकार्यप्रवर्तकं। कुलपापं पितृदोषं ग्रहबाधां च दारुणम्। अमावास्या पठन् स्तोत्रं सर्वशान्तिं लभेन्नरः। देवी दुर्गे नमस्तुभ्यं सर्वशक्तिस्वरूपिणी। दोषान् शेषान् शमय कृपया मयि वर्तय। नमः शिवाय शान्ताय सर्वदोषविनाशिने। क्लेशदुःखदारिद्र्यं हरे तव स्मरणं सदा। कुलदेव्यै नमो नित्यं रक्षां कुरु मम प्रिये। सर्वसङ्कटदोषघ्नीं नमामि त्वां सदा प्रिये। पितॄणां कृपया देवे जीवने स्याद्विघ्नहीनता। सन्तोषं च सुखं दद्यात् दुःखदोषविनाशिनी। शान्तिः पन्था गृहस्यैव वास्तुदोषविवर्जितः। मङ्गलं स्यात् सदा तत्र लक्ष्मीर्वसतु नित्यशः। ग्रहा सदा प्रपन्नः स्युः शान्तानो बाधकारिणः। मार्गेषु न बाधा च जीवनं स्यादनायसम्। नित्यं स्तोत्रं पठेत् कश्चित् दोषमुक्तो भवेत् ध्रुवम्। सर्वरोगविनाशश्च लाभो दीर्घायुषो भवेत्। अमावास्यां विशेषेण यः पठेत् श्रद्धयान्वितः सर्वदोषविनाशार्थं तस्य कार्यं सफल्यते। धर्मः पथं सदा पश्येत् कर्मसु स्फूर्तिमागतः सद्गतिर्नियता तस्य जन्म जन्मानि पूज्यते। इति स्तोत्रं महामूल्यं सर्वदोषविनाशनं श्रद्धया यः पठेन्नित्यं स भाग्यवान् भवेत् ध्रुवम्। श्रीगणेशं नमस्कृत्य सर्वदोषविनाशकं शुभदं मङ्गलं नित्यं सर्वकार्यप्रवर्तकं कुलपापं पितृदोषं ग्रहबाधां च दारुणम् अमावास्या पठन् स्तोत्रं सर्वशान्तिं लभेन्नरः। देवी दुर्गे नमस्तुभ्यं सर्वशक्तिस्वरूपिणी दोषान् शेषान् शमय कृपया मयि वर्तय। नमः शिवाय शान्ताय सर्वदोषविनाशिने क्लेशदुःखदारिद्र्यं हरे तव स्मरणं सदा। कुलदेव्यै नमो नित्यं रक्षां कुरु मम प्रिये सर्वसङ्कटदोषघ्नीं नमामि त्वां सदा प्रिये। पितॄणां कृपया देवे जीवने स्याद्विघ्नहीनता सन्तोषं च सुखं दद्यात् दुःखदोषविनाशिनी। शान्तिः पन्था गृहस्यैव वास्तुदोषविवर्जितः मङ्गलं स्यात् सदा तत्र लक्ष्मीर्वसतु नित्यशः। ग्रहा सदा प्रपन्नः स्युः शान्तानो बाधकारिणः मार्गेषु न बाधा च जीवनं स्यादनायसं। नित्यं स्तोत्रं पठेत् कश्चित् दोषमुक्तो भवेत् ध्रुवम्। सर्वरोगविनाशश्च लाभो दीर्घायुषो भवेत्। अमावास्यां विशेषेण यः पठेत् श्रद्धयान्वितः सर्वदोषविनाशार्थं तस्य कार्यं सफल्यते। धर्मः पथं सदा पश्येत् कर्मसु स्फूर्तिमागतः सद्गतिर्नियता तस्य जन्म जन्मानि पूज्यते। इति स्तोत्रं महामूल्यं सर्वदोषविनाशनं श्रद्धया यः पठेन्नित्यं स भाग्यवान् भवेत् ध्रुवम्। श्रीगणेशं नमस्कृत्य सर्वदोषविनाशकं शुभदं मङ्गलं नित्यं सर्वकार्यप्रवर्तकं कुलपापं पितृदोषं ग्रहबाधां च दारुणम् अमावास्या पठन् स्तोत्रं सर्वशान्तिं लभेन्नरः। देवी दुर्गे नमस्तुभ्यं सर्वशक्तिस्वरूपिणी दोषान् शेषान् शमय कृपया मयि वर्तय। नमः शिवाय शान्ताय सर्वदोषविनाशिने क्लेशदुःखदारिद्र्यं हरे तव स्मरणं सदा। कुलदेव्यै नमो नित्यं रक्षां कुरु मम प्रिये सर्वसङ्कटदोषघ्नीं नमामि त्वां सदा प्रिये। पितॄणां कृपया देवे जीवने स्याद्विघ्नहीनता सन्तोषं च सुखं दद्यात् दुःखदोषविनाशिनी। शान्तिः पन्था गृहस्यैव वास्तुदोषविवर्जितः मङ्गलं स्यात् सदा तत्र लक्ष्मीर्वसतु नित्यशः। ग्रहा सदा प्रपन्नाः स्युः शान्तानो बाधकारिणः। मार्गेषु न बाधा च जीवनं स्यादनायसं। नित्यं स्तोत्रं पठेत् कश्चित् दोषमुक्तो भवेद् ध्रुवम्। सर्वरोगविनाशश्च लाभो दीर्घायुषो भवेत्। अमावास्यां विशेषेण यः पठेत् श्रद्धयान्वितः सर्वदोषविनाशार्थं तस्य कार्यं सफल्यते। धर्मः पथं सदा पश्येत् कर्मसु स्फूर्तिमागतः। सद्गतिर्नियता तस्य जन्म जन्मानि पूज्यते। इति स्तोत्रं महामूल्यं सर्वदोषविनाशनं। श्रद्धया यः पठेत् नित्यं स भाग्यवान् भवेत् ध्रुवम्। श्रीगणेशं नमस्कृत्य सर्वदोषविनाशकं शुभदं मङ्गलं नित्यं सर्वकार्यप्रवर्तकं। कुलपापं पितृदोषं ग्रहबाधां च दारुणम्। अमावास्या पठन् स्तोत्रं सर्वशान्तिं लभेन्नरः। देवी दुर्गे नमस्तुभ्यं सर्वशक्तिस्वरूपिणी। दोषान् शेषान् शमय कृपया मयि वर्तय। नमः शिवाय शान्ताय सर्वदोषविनाशिने। क्लेशदुःखदारिद्र्यं हरे तव स्मरणं सदा। कुलदेव्यै नमो नित्यं रक्षां कुरु मम प्रिये। सर्वसङ्कटदोषघ्नीं नमामि त्वां सदा प्रिये। पितॄणां कृपया देवे जीवने स्याद्विघ्नहीनता। सन्तोषं च सुखं दद्यात् दुःखदोषविनाशिनी। शान्तिः पन्था गृहस्यैव वास्तुदोषविवर्जितः। मङ्गलं स्यात् सदा तत्र लक्ष्मीर्वसतु नित्यशः। ग्रहा सदा प्रपन्नाः स्युः शान्तानो बाधकारिणः। मार्गेषु न बाधा च जीवनं स्यादनायसं। नित्यं स्तोत्रं पठेत् कश्चित् दोषमुक्तो भवेद् ध्रुवम्। सर्वरोगविनाशश्च लाभो दीर्घायुषो भवेत्। अमावास्यां विशेषेण यः पठेत् श्रद्धयान्वितः सर्वदोषविनाशार्थं तस्य कार्यं सफल्यते। धर्मः पथं सदा पश्येत् कर्मसु स्फूर्तिमागतः। सद्गतिर्नियता तस्य जन्म जन्मानि पूज्यते। इति स्तोत्रं महामूल्यं सर्वदोषविनाशनं। श्रद्धया यः पठेत् नित्यं स भाग्यवान् भवेत् ध्रुवम्। श्रीगणेशं नमस्कृत्य सर्वदोषविनाशकं शुभदं मङ्गलं नित्यं सर्वकार्यप्रवर्तकं। कुलपापं पितृदोषं ग्रहबाधां च दारुणम्। अमावास्या पठन् स्तोत्रं सर्वशान्तिं लभेन्नरः। देवी दुर्गे नमस्तुभ्यं सर्वशक्तिस्वरूपिणी। दोषान् शेषान् शमय कृपया मयि वर्तय। नमः शिवाय शान्ताय सर्वदोषविनाशिने। क्लेशदुःखदारिद्र्यं हरे तव स्मरणं सदा। कुलदेव्यै नमो नित्यं रक्षां कुरु मम प्रिये। सर्वसङ्कटदोषघ्नीं नमामि त्वां सदा प्रिये। पितॄणां कृपया देवे जीवने स्याद्विघ्नहीनता। सन्तोषं च सुखं दद्यात् दुःखदोषविनाशिनी। शान्तिः पन्था गृहस्यैव वास्तुदोषविवर्जितः। मङ्गलं स्यात् सदा तत्र लक्ष्मीर्वसतु नित्यशः। ग्रहाः सदा प्रपन्नाः स्युः शान्तानो बाधकारिणः। मार्गेषु न बाधा च जीवनं स्यादनायसम्। नित्यं स्तोत्रं पठेत् कश्चित् दोषमुक्तो भवेत् ध्रुवम्। सर्वरोगविनाशश्च लाभो दीर्घायुषो भवेत्। अमावास्यां विशेषेण यः पठेत् श्रद्धयान्वितः सर्वदोषविनाशार्थं तस्य कार्यं सफल्यते। धर्मः पथं सदा पश्येत् कर्मसु स्फूर्तिमागतः। सद्गतिर्नियता तस्य जन्म जन्मानि पूज्यते। इति स्तोत्रं महामूल्यं सर्वदोषविनाशनं। श्रद्धया यः पठेत् नित्यं स भाग्यवान् भवेत् ध्रुवम्। श्रीगणेशं नमस्कृत्य सर्वदोषविनाशकं शुभदं मङ्गलं नित्यं सर्वकार्यप्रवर्तकं। कुलपापं पितृदोषं ग्रहबाधां च दारुणम्। अमावास्या पठन् स्तोत्रं सर्वशान्तिं लभेन्नरः। देवी दुर्गे नमस्तुभ्यं सर्वशक्तिस्वरूपिणी। दोषान् शेषान् शमय कृपया मयि वर्तय। नमः शिवाय शान्ताय सर्वदोषविनाशिने। क्लेशदुःखदारिद्र्यं हरे तव स्मरणं सदा। कुलदेव्यै नमो नित्यं रक्षां कुरु मम प्रिये। सर्वसङ्कटदोषघ्नीं नमामि त्वां सदा प्रिये। पितॄणां कृपया देवे जीवने स्याद्विघ्नहीनता। सन्तोषं च सुखं दद्यात् दुःखदोषविनाशिनी। शान्तिः पन्था गृहस्यैव वास्तुदोषविवर्जितः। मङ्गलं स्यात् सदा तत्र लक्ष्मीर्वसतु नित्यशः। ग्रहाः सदा प्रपन्नाः स्युः शान्तानो बाधकारिणः। मार्गेषु न बाधा च जीवनं स्यादनायसम्। नित्यं स्तोत्रं पठेत् कश्चित् दोषमुक्तो भवेत् ध्रुवम्। सर्वरोगविनाशश्च लाभो दीर्घायुषो भवेत्। अमावास्यां विशेषेण यः पठेत् श्रद्धयान्वितः सर्वदोषविनाशार्थं तस्य कार्यं सफल्यते। धर्मः पथं सदा पश्येत् कर्मसु स्फूर्तिमागतः। सद्गतिर्नियता तस्य जन्म जन्मानि पूज्यते। इति स्तोत्रं महामूल्यं सर्वदोषविनाशनं। श्रद्धया यः पठेत् नित्यं स भाग्यवान् भवेत् ध्रुवम्। श्रीगणेशं नमस्कृत्य सर्वदोषविनाशकं शुभदं मङ्गलं नित्यं सर्वकार्यप्रवर्तकं। कुलपापं पितृदोषं ग्रहबाधां च दारुणम्। अमावास्या पठन् स्तोत्रं सर्वशान्तिं लभेन्नरः। देवी दुर्गे नमस्तुभ्यं सर्वशक्तिस्वरूपिणी। दोषान् शेषान् शमय कृपया मयि वर्तय। नमः शिवाय शान्ताय सर्वदोषविनाशिने। क्लेशदुःखदारिद्र्यं हरे तव स्मरणं सदा। कुलदेव्यै नमो नित्यं रक्षां कुरु मम प्रिये। सर्वसङ्कटदोषघ्नीं नमामि त्वां सदा प्रिये। पितॄणां कृपया देवी जीवने स्याद्विघ्नहीनता। सन्तोषं च सुखं दद्यात् दुःखदोषविनाशिनी। शान्तिः पन्था गृहस्यैव वास्तुदोषविवर्जितः। मङ्गलं स्यात् सदा तत्र लक्ष्मीर्वसतु नित्यशः। ग्रहाः सदा प्रपन्नाः स्युः शान्तानो बाधकारिणः। मार्गेषु न बाधा च जीवनं स्यादनायसम्। नित्यं स्तोत्रं पठेत् कश्चित् दोषमुक्तो भवेत् ध्रुवम्। सर्वरोगविनाशश्च लाभो दीर्घायुषो भवेत्। अमावास्यां विशेषेण यः पठेत् श्रद्धयान्वितः सर्वदोषविनाशार्थं तस्य कार्यं सफल्यते। धर्मः पथं सदा पश्येत् कर्मसु स्फूर्तिमागतः। सद्गतिर्नियता तस्य जन्म जन्मानि पूज्यते। इति स्तोत्रं महामूल्यं सर्वदोषविनाशनं। श्रद्धया यः पठेत् नित्यं स भाग्यवान् भवेत् ध्रुवम्। श्रीगणेशं नमस्कृत्य सर्वदोषविनाशकं शुभदं मङ्गलं नित्यं सर्वकार्यप्रवर्तकं। कुलपापं पितृदोषं ग्रहबाधां च दारुणम्। अमावास्या पठन् स्तोत्रं सर्वशान्तिं लभेन्नरः। देवी दुर्गे नमस्तुभ्यं सर्वशक्तिस्वरूपिणी। दोषान् शेषान् शमय कृपया मयि वर्तय। नमः शिवाय शान्ताय सर्वदोषविनाशिने। क्लेशदुःखदारिद्र्यं हरे तव स्मरणं सदा। कुलदेव्यै नमो नित्यं रक्षां कुरु मम प्रिये। सर्वसङ्कटदोषघ्नीं नमामि त्वां सदा प्रिये। पितॄणां कृपया देवी जीवने स्याद्विघ्नहीनता। सन्तोषं च सुखं दद्यात् दुःखदोषविनाशिनी। शान्तिः पन्था गृहस्यैव वास्तुदोषविवर्जितः। मङ्गलं स्यात् सदा तत्र लक्ष्मीर्वसतु नित्यशः। ग्रहाः सदा प्रपन्नाः स्युः शान्तानो बाधकारिणः। मार्गेषु न बाधा च जीवनं स्यादनायसम्। नित्यं स्तोत्रं पठेत् कश्चित् दोषमुक्तो भवेत् ध्रुवम्। सर्वरोगविनाशश्च लाभो दीर्घायुषो भवेत्। अमावास्यां विशेषेण यः पठेत् श्रद्धयान्वितः सर्वदोषविनाशार्थं तस्य कार्यं सफल्यते। धर्मः पथं सदा पश्येत् कर्मसु स्फूर्तिमागतः। सद्गतिर्नियता तस्य जन्म जन्मानि पूज्यते। इति स्तोत्रं महामूल्यं सर्वदोषविनाशनं। श्रद्धया यः पठेत् नित्यं स भाग्यवान् भवेत् ध्रुवम्। श्रीगणेशं नमस्कृत्य सर्वदोषविनाशकं शुभदं मङ्गलं नित्यं सर्वकार्यप्रवर्तकं। कुलपापं पितृदोषं ग्रहबाधां च दारुणम्। अमावास्या पठन् स्तोत्रं सर्वशान्तिं लभेन्नरः। देवी दुर्गे नमस्तुभ्यं सर्वशक्तिस्वरूपिणी। दोषान् शेषान् शमय कृपया मयि वर्तय। नमः शिवाय शान्ताय सर्वदोषविनाशिने क्लेशदुःखदारिद्र्यं हरे तव स्मरणं सदा। कुलदेव्यै नमो नित्यं रक्षां कुरु मम प्रिये सर्वसङ्कटदोषघ्नीं नमामि त्वां सदा प्रिये। पितॄणां कृपया देवे जीवने स्याद्विघ्नहीनता सन्तोषं च सुखं दद्यात् दुःखदोषविनाशिनी। शान्तिः पन्था गृहस्यैव वास्तुदोषविवर्जितः मङ्गलं स्यात् सदा तत्र लक्ष्मीर्वसतु नित्यशः। ग्रहा सदा प्रपन्नः स्युः शान्तानो बाधकारिणः मार्गेषु न बाधा च जीवनं स्यादनायसम्। नित्यं स्तोत्रं पठेत् कश्चित् दोषमुक्तो भवेत् ध्रुवम्। सर्वरोगविनाशश्च लाभो दीर्घायुषो भवेत्। अमावास्यां विशेषेण यः पठेत् श्रद्धयान्वितः सर्वदोषविनाशार्थं तस्य कार्यं सफल्यते। धर्मः पथं सदा पश्येत् कर्मसु स्फूर्तिमागतः सद्गतिर्नियता तस्य जन्म जन्मानि पूज्यते। इति स्तोत्रं महामूल्यं सर्वदोषविनाशनं श्रद्धया यः पठेत् नित्यं स भाग्यवान् भवेत् ध्रुवम्। श्रीगणेशं नमस्कृत्य सर्वदोषविनाशकं शुभदं मङ्गलं नित्यं सर्वकार्यप्रवर्तकं कुलपापं पितृदोषं ग्रहबाधां च दारुणम्। अमावास्या पठन् स्तोत्रं सर्वशान्तिं लभेन्नरः। देवी दुर्गे नमस्तुभ्यं सर्वशक्तिस्वरूपिणी दोषान् शेषान् शमय कृपया मयि वर्तय। नमः शिवाय शान्ताय सर्वदोषविनाशिने क्लेशदुःखदारिद्र्यं हरे तव स्मरणं सदा। कुलदेव्यै नमो नित्यं रक्षां कुरु मम प्रिये सर्वसङ्कटदोषघ्नीं नमामि त्वां सदा प्रिये। पितॄणां कृपया देवे जीवने स्याद्विघ्नहीनता सन्तोषं च सुखं दद्यात् दुःखदोषविनाशिनी। शान्तिः पन्था गृहस्यैव वास्तुदोषविवर्जितः मङ्गलं स्यात् सदा तत्र लक्ष्मीर्वसतु नित्यशः। ग्रहा सदा प्रपन्नः स्युः शान्तानो बाधकारिणः मार्गेषु न बाधा च जीवनं स्यादनायसम्। नित्यं स्तोत्रं पठेत् कश्चित् दोषमुक्तो भवेत् ध्रुवम्। सर्वरोगविनाशश्च लाभो दीर्घायुषो भवेत्। अमावास्यां विशेषेण यः पठेत् श्रद्धयान्वितः सर्वदोषविनाशार्थं तस्य कार्यं सफल्यते। धर्मः पथं सदा पश्येत् कर्मसु स्फूर्तिमागतः सद्गतिर्नियता तस्य जन्म जन्मानि पूज्यते। इति स्तोत्रं महामूल्यं सर्वदोषविनाशनं श्रद्धया यः पठेत् नित्यं स भाग्यवान् भवेत् ध्रुवम्। श्रीगणेशं नमस्कृत्य सर्वदोषविनाशकं शुभदं मङ्गलं नित्यं सर्वकार्यप्रवर्तकं। कुलपापं पितृदोषं ग्रहबाधां च दारुणम्। अमावास्या पठन् स्तोत्रं सर्वशान्तिं लभेन्नरः। देवी दुर्गे नमस्तुभ्यं सर्वशक्तिस्वरूपिणी। दोषान् शेषान् शमय कृपया मयि वर्तय। नमः शिवाय शान्ताय सर्वदोषविनाशिने। क्लेशदुःखदारिद्र्यं हरे तव स्मरणं सदा। कुलदेव्यै नमो नित्यं रक्षां कुरु मम प्रिये। सर्वसङ्कटदोषघ्नीं नमामि त्वां सदा प्रिये। पितॄणां कृपया देवे जीवने स्याद्विघ्नहीनता। सन्तोषं च सुखं दद्यात् दुःखदोषविनाशिनी। शान्तिः पन्था गृहस्यैव वास्तुदोषविवर्जितः। मङ्गलं स्यात् सदा तत्र लक्ष्मीर्वसतु नित्यशः। ग्रहाः सदा प्रपन्नाः स्युः शान्तानो बाधकारिणः। मार्गेषु न बाधा च जीवनं स्यादनायसम्। नित्यं स्तोत्रं पठेत् कश्चित् दोषमुक्तो भवेत् ध्रुवम्। सर्वरोगविनाशश्च लाभो दीर्घायुषो भवेत्। अमावास्यां विशेषेण यः पठेत् श्रद्धयान्वितः। सर्वदोषविनाशार्थं तस्य कार्यं सफल्यते। धर्मः पथं सदा पश्येत् कर्मसु स्फूर्तिमागतः। सद्गतिर्नियता तस्य जन्म जन्मानि पूज्यते। इति स्तोत्रं महामूल्यं सर्वदोषविनाशनं। श्रद्धया यः पठेन्नित्यं स भाग्यवान् भवेत् ध्रुवम्। श्रीगणेशं नमस्कृत्य सर्वदोषविनाशकं शुभदं मङ्गलं नित्यं सर्वकार्यप्रवर्तकं। कुलपापं पितृदोषं ग्रहबाधां च दारुणम्। अमावास्या पठन् स्तोत्रं सर्वशान्तिं लभेन्नरः। देवी दुर्गे नमस्तुभ्यं सर्वशक्तिस्वरूपिणी। दोषान् शेषान् शमय कृपया मयि वर्तय। नमः शिवाय शान्ताय सर्वदोषविनाशिने। क्लेशदुःखदारिद्र्यं हरे तव स्मरणं सदा। कुलदेव्यै नमो नित्यं रक्षां कुरु मम प्रिये। सर्वसङ्कटदोषघ्नीं नमामि त्वां सदा प्रिये। पितॄणां कृपया देवे जीवने स्याद्विघ्नहीनता। सन्तोषं च सुखं दद्यात् दुःखदोषविनाशिनी। शान्तिः पन्था गृहस्यैव वास्तुदोषविवर्जितः। मङ्गलं स्यात् सदा तत्र लक्ष्मीर्वसतु नित्यशः। ग्रहाः सदा प्रपन्नाः स्युः शान्तानो बाधकारिणः। मार्गेषु न बाधा च जीवनं स्यादनायसम्। नित्यं स्तोत्रं पठेत् कश्चित् दोषमुक्तो भवेत् ध्रुवम्। सर्वरोगविनाशश्च लाभो दीर्घायुषो भवेत्। अमावास्यां विशेषेण यः पठेत् श्रद्धयान्वितः। सर्वदोषविनाशार्थं तस्य कार्यं सफल्यते। धर्मः पथं सदा पश्येत् कर्मसु स्फूर्तिमागतः। सद्गतिर्नियता तस्य जन्म जन्मानि पूज्यते। इति स्तोत्रं महामूल्यं। सर्वदोषविनाशनं श्रद्धया यः पठेन्नित्यं स भाग्यवान् भवेत् ध्रुवम्। श्रीगणेशं नमस्कृत्य सर्वदोषविनाशकं शुभदं मङ्गलं नित्यं सर्वकार्यप्रवर्तकं कुलपापं पितृदोषं ग्रहबाधां च दारुणम् अमावास्या पठन् स्तोत्रं सर्वशान्तिं लभेन्नरः। देवी दुर्गे नमस्तुभ्यं सर्वशक्तिस्वरूपिणी दोषान् शेषान् शमय कृपया मयि वर्तय। नमः शिवाय शान्ताय सर्वदोषविनाशिने क्लेशदुःखदारिद्र्यं हरे तव स्मरणं सदा। कुलदेव्यै नमो नित्यं रक्षां कुरु मम प्रिये सर्वसङ्कटदोषघ्नीं नमामि त्वां सदा प्रिये। पितॄणां कृपया देवे जीवने स्याद्विघ्नहीनता सन्तोषं च सुखं दद्यात् दुःखदोषविनाशिनी। शान्तिः पन्था गृहस्यैव वास्तुदोषविवर्जितः मङ्गलं स्यात् सदा तत्र लक्ष्मीर्वसतु नित्यशः। ग्रहाः सदा प्रपन्नाः स्युः शान्तानो बाधकारिणः मार्गेषु न बाधा च जीवनं स्यादनायसम्। नित्यं स्तोत्रं पठेत् कश्चित् दोषमुक्तो भवेत् ध्रुवम्। सर्वरोगविनाशश्च लाभो दीर्घायुषो भवेत्। अमावास्यां विशेषेण यः पठेत् श्रद्धयान्वितः सर्वदोषविनाशार्थं तस्य कार्यं सफल्यते। धर्मः पथं सदा पश्येत् कर्मसु स्फूर्तिमागतः सद्गतिर्नियता तस्य जन्म जन्मानि पूज्यते। इति स्तोत्रं महामूल्यं सर्वदोषविनाशनं श्रद्धया यः पठेन्नित्यं स भाग्यवान् भवेत् ध्रुवम्। श्रीगणेशं नमस्कृत्य सर्वदोषविनाशकं शुभदं मङ्गलं नित्यं सर्वकार्यप्रवर्तकं कुलपापं पितृदोषं ग्रहबाधां च दारुणम् अमावास्या पठन् स्तोत्रं सर्वशान्तिं लभेन्नरः। देवी दुर्गे नमस्तुभ्यं सर्वशक्तिस्वरूपिणी दोषान् शेषान् शमय कृपया मयि वर्तय। नमः शिवाय शान्ताय सर्वदोषविनाशिने क्लेशदुःखदारिद्र्यं हरे तव स्मरणं सदा। कुलदेव्यै नमो नित्यं रक्षां कुरु मम प्रिये सर्वसङ्कटदोषघ्नीं नमामि त्वां सदा प्रिये। पितॄणां कृपया देवे जीवने स्याद्विघ्नहीनता सन्तोषं च सुखं दद्यात् दुःखदोषविनाशिनी। शान्तिः पन्था गृहस्यैव वास्तुदोषविवर्जितः मङ्गलं स्यात् सदा तत्र लक्ष्मीर्वसतु नित्यशः। ग्रहाः सदा प्रपन्नाः स्युः शान्तानो बाधकारिणः मार्गेषु न बाधा च जीवनं स्यादनायसम्। नित्यं स्तोत्रं पठेत् कश्चित् दोषमुक्तो भवेत् ध्रुवम्। सर्वरोगविनाशश्च लाभो दीर्घायुषो भवेत्। अमावास्यां विशेषेण यः पठेत् श्रद्धयान्वितः सर्वदोषविनाशार्थं। तस्य कार्यं सफल्यते। धर्मः पथं सदा पश्येत् कर्मसु स्फूर्तिमागतः। सद्गतिर्नियता तस्य जन्म जन्मानि पूज्यते। इति स्तोत्रं महामूल्यं सर्वदोषविनाशनं। श्रद्धया यः पठेन्नित्यं स भाग्यवान् भवेत् ध्रुवम्। श्रीगणेशं नमस्कृत्य सर्वदोषविनाशकं शुभदं मङ्गलं नित्यं सर्वकार्यप्रवर्तकं। कुलपापं पितृदोषं ग्रहबाधां च दारुणम्। अमावास्या पठन् स्तोत्रं सर्वशान्तिं लभेन्नरः। देवी दुर्गे नमस्तुभ्यं सर्वशक्तिस्वरूपिणी। दोषान् शेषान् शमय कृपया मयि वर्तय। नमः शिवाय शान्ताय सर्वदोषविनाशिने। क्लेशदुःखदारिद्र्यं हरे तव स्मरणं सदा। कुलदेव्यै नमो नित्यं रक्षां कुरु मम प्रिये। सर्वसङ्कटदोषघ्नीं नमामि त्वां सदा प्रिये। पितॄणां कृपया देवे जीवने स्याद्विघ्नहीनता। सन्तोषं च सुखं दद्यात् दुःखदोषविनाशिनी। शान्तिः पन्था गृहस्यैव वास्तुदोषविवर्जितः। मङ्गलं स्यात् सदा तत्र लक्ष्मीर्वसतु नित्यशः। ग्रहा सदा प्रपन्नः स्युः शान्तानो बाधकारिणः। मार्गेषु न बाधा च जीवनं स्यादनायसं। नित्यं स्तोत्रं पठेत् कश्चित् दोषमुक्तो भवेत् ध्रुवम्। सर्वरोगविनाशश्च लाभो दीर्घायुषो भवेत्। अमावास्यां विशेषेण यः पठेत् श्रद्धयान्वितः। सर्वदोषविनाशार्थं तस्य कार्यं सफल्यते। धर्मः पथं सदा पश्येत् कर्मसु स्फूर्तिमागतः। सद्गतिर्नियता तस्य जन्म जन्मानि पूज्यते। इति स्तोत्रं महामूल्यं सर्वदोषविनाशनं। श्रद्धया यः पठेन्नित्यं स भाग्यवान् भवेत् ध्रुवम्। श्रीगणेशं नमस्कृत्य सर्वदोषविनाशकं शुभदं मङ्गलं नित्यं सर्वकार्यप्रवर्तकं। कुलपापं पितृदोषं ग्रहबाधां च दारुणम्। अमावास्या पठन् स्तोत्रं सर्वशान्तिं लभेन्नरः। देवी दुर्गे नमस्तुभ्यं सर्वशक्तिस्वरूपिणी। दोषान् शेषान् शमय कृपया मयि वर्तय। नमः शिवाय शान्ताय सर्वदोषविनाशिने। क्लेशदुःखदारिद्र्यं हरे तव स्मरणं सदा। कुलदेव्यै नमो नित्यं रक्षां कुरु मम प्रिये। सर्वसङ्कटदोषघ्नीं नमामि त्वां सदा प्रिये। पितॄणां कृपया देवे जीवने स्याद्विघ्नहीनता। सन्तोषं च सुखं दद्यात् दुःखदोषविनाशिनी। शान्तिः पन्था गृहस्यैव वास्तुदोषविवर्जितः। मङ्गलं स्यात् सदा तत्र लक्ष्मीर्वसतु नित्यशः। ग्रहा सदा प्रपन्नः स्युः शान्तानो बाधकारिणः। मार्गेषु न बाधा च जीवनं स्यादनायसं। नित्यं स्तोत्रं पठेत् कश्चित्। दोषमुक्तो भवेद्ध्रुवम्। सर्वरोगविनाशश्च लाभो दीर्घायुषो भवेत्। अमावास्यां विशेषेण यः पठेत् श्रद्धयान्वितः सर्वदोषविनाशार्थं तस्य कार्यं सफल्यते। धर्मः पथं सदा पश्येत् कर्मसु स्फूर्तिमागतः। सद्गतिर्नियता तस्य जन्म जन्मानि पूज्यते। इति स्तोत्रं महामूल्यं सर्वदोषविनाशनं। श्रद्धया यः पठेत् नित्यं स भाग्यवान् भवेत् ध्रुवम्। श्रीगणेशं नमस्कृत्य सर्वदोषविनाशकं शुभदं मङ्गलं नित्यं सर्वकार्यप्रवर्तकं। कुलपापं पितृदोषं ग्रहबाधां च दारुणम्। अमावास्या पठन् स्तोत्रं सर्वशान्तिं लभेन्नरः। देवी दुर्गे नमस्तुभ्यं सर्वशक्तिस्वरूपिणी। दोषान् शेषान् शमय कृपया मयि वर्तय। नमः शिवाय शान्ताय सर्वदोषविनाशिने। क्लेशदुःखदारिद्र्यं हरे तव स्मरणं सदा। कुलदेव्यै नमो नित्यं रक्षां कुरु मम प्रिये। सर्वसङ्कटदोषघ्नीं नमामि त्वां सदा प्रिये। पितॄणां कृपया देवे जीवने स्याद्विघ्नहीनता। सन्तोषं च सुखं दद्यात् दुःखदोषविनाशिनी। शान्तिः पन्था गृहस्यैव वास्तुदोषविवर्जितः। मङ्गलं स्यात् सदा तत्र लक्ष्मीर्वसतु नित्यशः। ग्रहा सदा प्रपन्नः स्युः शान्तानो बाधकारिणः। मार्गेषु न बाधा च जीवनं स्यादनायसम्। नित्यं स्तोत्रं पठेत् कश्चित् दोषमुक्तो भवेत् ध्रुवम्। सर्वरोगविनाशश्च लाभो दीर्घायुषो भवेत्। अमावास्यां विशेषेण यः पठेत् श्रद्धयान्वितः सर्वदोषविनाशार्थं तस्य कार्यं सफल्यते। धर्मः पथं सदा पश्येत् कर्मसु स्फूर्तिमागतः। सद्गतिर्नियता तस्य जन्म जन्मानि पूज्यते। इति स्तोत्रं महामूल्यं सर्वदोषविनाशनं। श्रद्धया यः पठेत् नित्यं स भाग्यवान् भवेत् ध्रुवम्। श्रीगणेशं नमस्कृत्य सर्वदोषविनाशकं शुभदं मङ्गलं नित्यं सर्वकार्यप्रवर्तकं। कुलपापं पितृदोषं ग्रहबाधां च दारुणम्। अमावास्या पठन् स्तोत्रं सर्वशान्तिं लभेन्नरः। देवी दुर्गे नमस्तुभ्यं सर्वशक्तिस्वरूपिणी। दोषान् शेषान् शमय कृपया मयि वर्तय। नमः शिवाय शान्ताय सर्वदोषविनाशिने। क्लेशदुःखदारिद्र्यं हरे तव स्मरणं सदा। कुलदेव्यै नमो नित्यं रक्षां कुरु मम प्रिये। सर्वसङ्कटदोषघ्नीं नमामि त्वां सदा प्रिये। पितॄणां कृपया देवे जीवने स्याद्विघ्नहीनता। सन्तोषं च सुखं दद्यात् दुःखदोषविनाशिनी। शान्तिः पन्था गृहस्यैव वास्तुदोषविवर्जितः। मङ्गलं स्यात् सदा तत्र लक्ष्मीर्वसतु नित्यशः। ग्रहा सदा प्रपन्नाः स्युः शान्तानो बाधकारिणः। मार्गेषु न बाधा च जीवनं स्यादनायसम्। नित्यं स्तोत्रं पठेत् कश्चित् दोषमुक्तो भवेत् ध्रुवम्। सर्वरोगविनाशश्च लाभो दीर्घायुषो भवेत्। अमावास्यां विशेषेण यः पठेत् श्रद्धयान्वितः सर्वदोषविनाशार्थं तस्य कार्यं सफल्यते। धर्मः पथं सदा पश्येत् कर्मसु स्फूर्तिमागतः। सद्गतिर्नियता तस्य जन्म जन्मानि पूज्यते। इति स्तोत्रं महामूल्यं सर्वदोषविनाशनं। श्रद्धया यः पठेत् नित्यं स भाग्यवान् भवेत् ध्रुवम्। श्री अमावस्या सम्पूर्णदोषनिवारण स्तोत्रम् सर्वेभ्यो देवार्पणमस्तु।